श्रेयान् भवतिरजायमानः तन्दिरासः कवयोन्नन्ति श्वार्यो मनसा देवेन्दः वज्रोद्रार्धे सूत्रकण्डं समर्पयामि। हरिः ॐ भूर्भुवः यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यात्सजं पुरस्तात् आयुक्षमुप्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। तिलक करिएगा भगवान को। श्रीखण्डं चन्दनं दिव्या गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। चन्दनस्योपरि अक्षतान् समर्पयामि सौभाग्यद्रव्याणि च समर्पयामि। ॐ नाभिर्मे चित्तं विज्ञानं आयुर्मे भसत आनन्दनन्दावाण्डौ मे भगः सौभाग्यं पशः। भ्यां पदव्यां धर्मोऽस्मि शिराज प्रतिष्ठितः। दूरवाङ्कुरान्